कः चित्राः गावः यस्य सः चित्रगुः चित्राः गावः यस्य सः चित्रगुः यस्य गावः अर्थः चित्राः गावः यस्य सः चित्रगुः यस्य गावः चित्राः वर्तन्ते सः चित्रगुः इति अर्थः। चित्रगुः कः? चित्रगुः अन्यः पुरुषः। हे चित्रगुम् आनय, चित्रगुम् आनय इत्यस्य अर्थः कः? कञ्चित् पुरुषम् आनय इत्यर्थः। तत्समीपे चित्राः गावः वर्तन्ते, अतः सः चित्रगुः भवति। इदानीं तपोधनम् आनय अबुद्वा, तपोधनम् आनय विग्रहवाक्यं कथं? तपः एव धनं यस्य सः तपोधनः। यस्य धनं तपः एव, अन्यद् धनं नास्ति, अतः सः तपोधनः। तपोधनम् आनय इत्युक्ते अत्र कञ्चित् पुरुषम् आनयति। तपःशब्दस्य अर्थः न भवति तत्र, धनशब्दस्यापि अर्थः नास्ति। तपोधनः कः? पुरुषः। अयं तपोधनः। तपोधनम् आनय, एवम् आनयति। तपःशब्दस्य धनशब्दस्य अर्थः तत्र न प्रश्लिष्टः, न अन्तर्भूतः पुरुषः इत्यर्थः। तपोधनः पुरुषः इति। इदानीं ब्रह्मादयः मुनयोतसिद्धाः सत्त्वैकतानगतयो वचसां प्रवाही इत्युक्तं किल। प्रह्लादः स्तोत्रं करोति। ब्रह्मादयः, ब्रह्मा आदिः येषान्ते ब्रह्मादयः, ब्रह्मोऽपि अन्तर्भूतः तत्र। ब्रह्म आदिः येषां ब्रह्मा आदिः भवति, ते ब्रह्मादयः। अर्थात् शिवः, इन्द्रः, सर्वे ऋषयः, सर्वे देवाः, ब्रह्मादयः सुरगणाः, सर्वे सुरगणाः। के ते सुरगणाः? ब्रह्मादयः सुरगणाः। ब्रह्मा अपि तत्र अन्तर्भूतः। तद्गुणसंविज्ञानबहिर्विहौ तथैव भवति। क्वचित् स्थले किं भवति? तं विहाय अन्येषामेव कथनं भवति। तर्हि अतद्गुणसंविज्ञानबहुर्विः इत्यर्थः। इदानीं ब्रह्मादयः सुरगणाः इत्यत्र ब्रह्मादयः इति शब्दस्य बहुर्वीसमासः भवति। कथं? ब्रह्मा आदिः येषां ते ब्रह्मादयः, येषां सुराणाम् आदिः ब्रह्मा, अतः ते ब्रह्मादयः। एवञ्च ब्रह्मादयः सुरगणाः भगवन्तं प्रति गतवन्तः। एवं चिन्तयतु, भगवन्तं प्रति गतवन्तः। तत्र भगवन्तं प्रति ब्रह्मा गतवान् वा न वा? ब्रह्मापि गतवान्। अतः ब्रह्मशब्दस्य अर्थः तत्र गृहीतः अस्माभिः, अतः तद्गुणसंविज्ञानबहिर्विः इति उच्यते। सोऽपि तत्र प्लष्टिष्टः, सोऽपि तत्र गुणीभूतत्वेन अन्तर्भूतः सः, अतः तद्गुणसंविज्ञानबहिर्विः। अतद्गुणसंविज्ञानबहुर्विहो किं भवति? शिवादिकाः गणेशं स्तुवन्ति इति अहं वदामि। शिवादयः अथवा ब्रह्मादयः गणेशं स्तोत्रं कुर्वन्ति इति वदामि। अत्र ब्रह्मा वर्तते, अन्ये देवाः वर्तन्ते। अहं वदामि ब्रह्मादयः गणेशं स्तोत्रं कुर्वन्ति।
इदानीं ब्रह्मा आदिः येषां ते ब्रह्मादयः विग्रहवाक्यम् एवमेव ज्ञातं वा येषाम् इन्द्रादीनां ब्रह्मा आदिः वर्तते परन्तु तदन्तु ब्रह्मा स्तुतिं न करोति इति ब्रह्माणं विहाय यदि केवलम् अन्येषाम् एव यदि ग्रहणं भवति तर्हि अतद्गुणसंविज्ञान बहुर्विः द्रष्टुं किमपि न भवति तत्र अस्माभिः उच्यते अत्र अतद्गुणसंविज्ञान बहुर्विः तद्गुणसंविज्ञान बहुर्विः इति अतः यदा भगवन्तं प्रति गतवन्तः ब्रह्मादयः सुरगणा मुनयोऽथ सिद्धा सत्त्वैकतानगतयो वदतं प्रवाहैः इति स्तोत्रं करोति प्रह्लादः तदानीं कथं भवति तदानीं ब्रह्मादयः इत्युक्ते ब्रह्मोऽपि तत्र अन्तर्भूतः सोऽपि तत्र गत्वा भगवतः पुरतः तत्र स्थित्वा प्रार्थनां चकार अत्र न तथा न ब्रह्मादयः इन्द्रं स्तुवन्ति इति यदि उच्यते ब्रह्मा स्तोत्रं न करोति इन्द्रम् एवञ्च ब्रह्माणं विहाय आदयः अन्ये गणेशः सूर्यः चन्द्रः निरुतिः अन्ये जनाः आसन् ते स्तोत्रं कुर्वन्ति इत्यर्थः तदानीम् अतद्गुणसंविज्ञान बहुर्विः अत्रैव इदानीम् अहम् एकवारं भाष्यं पठित्वा अत्र यद्वर्तते तस्य अर्थं वदामि केवलं भाष्यस्य अर्थम् अनन्तरं टीकां पश्यामः अन्यथा किं भवति भवतां कृते कन्फ्यूस् भवति इदानीं जन्माद्यस्यतः इदानीं स्वीकरोतु उपलब्धं वा भाष्यं सामान्यरूपेण अर्थः एवं भवति जन्मादि इति तद्गुणसंविज्ञानबहुर्वीहिणा जन्मस्थितिभङ्गादि बोध्यते इति लिखितं भाष्ये उपलब्धं वा तद्गुणसंविज्ञानबहुर्वीहिणा अत एव उच्यते अत्र तद्गुणसंविज्ञानबहुर्वीहिः अतः जन्मादि अस्य यतः इति सूत्रस्य पदच्छेदः जन्मादि किं जगत् इत्यर्थः अस्य जन्मादि अस्य यतः संभवति तद्ब्रह्म इत्यर्थः जन्मादि इत्यस्य विग्रहवाक्यं कृतं जन्म आदि यस्य तत् जन्मादि किं जगत् एवञ्च जगतः जन्म स्वीकरणीयं वा न वा जन्मापि एवं चेत् तद्गुणसंविज्ञान बहुर्विः यदि जन्म विहाय केवलं स्थितिलयादिकं यदि स्वीकुर्वन्ति तर्हि अतद्गुणसंविज्ञान बहुर्विः तदेव उच्यते तद्गुणसंविज्ञानेन बहुर्वीहिणा अत्र जन्मस्थितिभङ्गादि बोध्यते नैव तत्र सूक्ष्मं किं नाम जन्मस्थितिभङ्गाः बोध्यन्ते इति न लिखितम् आदि इति वर्तते अन्यथा किं भवति अद्वैतभाष्ये यथा उक्तं तथा अत्रापि स्वीकृतम् इति ज्ञायते तथा न अतः जन्मस्थितिभङ्गादि ज्ञायते पुनः अत्र भङ्गादि अत्रापि पश्यतु जन्मस्थितिभङ्गाः आदौ यस्य तत् जन्मस्थितिभङ्गादि इति विग्रहवाक्यं पुनः एवञ्च तद्गुणसंज्ञानं बहिर्विः जन्म स्थिति भङ्ग इत्यादिकं स्वीकृत्य अनन्तरं नियमन ज्ञानाज्ञान बन्ध मोक्ष इति पञ्च
पुनः स्वीकुर्वन्ति अतः आदि इति शब्दः प्रयुक्तः जन्मभङ्गादि बोध्यते अस्य इदानीम् अस्य इति लिखितं पुनः एतत् कुतः सूत्रे अस्य इति वर्तते तस्य शब्दस्य अर्थः इदानीम् अत्र विव्रियते अस्य अतः किं करणीयं भवद्भिः अस्य इत्यनन्तरं डैशिङ्ग् करणीयम् अस्य इत्यस्य अर्थः इदानीम् अस्य चतुर्दशभुवनात्मकस्य विरिञ्च्यादि स्थावर अनन्तकर्तृभोक्तृयुक्तस्य नानाविधकर्मफल आयतनस्य जीव अतर्क्य अतिविचित्ररचनस्य विश्वस्य एतावदर्थः अस्य इत्यस्य अस्य नाम किं विश्वस्य कीदृशविश्वस्य चतुर्दशभुवनात्मकस्य एवञ्च चतुर्दशभुवनानि अस्मिन् विश्वे वर्तन्ते तादृशस्य अनन्तरं विरिञ्च्यादि स्थावर अनन्तकर्तृभोक्तृयुक्तस्य विरिञ्चिः वर्तते ब्रह्माण्डमारभ्य तृणपर्यन्तं विरिञ्च्यादि स्थावर अनन्तकर्तृभोक्तृयुक्तस्य अनन्त अत्र कर्तारः वर्तन्ते अनन्तभोक्तारः वर्तन्ते तैः युक्तम् इदं विश्वं तादृशस्य विश्वस्य इत्यर्थः नानाविधकर्मफल आयतनस्य अत्र अस्मिन् विश्वे किं वर्तते नानाविधकर्मफल आयतनं किम् इदं विश्वम् इति उच्यते नाना भोक्तृत्वयुक्तः नाना प्रकार कर्माणि अत्र वर्तन्ते कर्मणां फलान्यपि अत्र वर्तन्ते तादृश कर्मफलयुक्तम् इदं विश्वं तस्य अनन्तरं जीव अतर्क्य अतिविचित्ररचनस्य एतदेव उच्यते अनेनैव वाक्येन जीवः निराकृतः इदानीं ब्रह्मशब्देन पूर्वपक्षः किं ज्ञातं ब्रह्मशब्देनापि जीव एव ग्रहीतुमर्हति अतः अतातो ब्रह्मजिज्ञासा इत्यत्र अतातो जीवजिज्ञासा इति कुतः न अर्थः न भवति इति विचारः प्रस्तुतः अत एव उच्यते अत्र जीव अतर्क्य अतिविचित्ररचनस्य यः कोऽपि जीवः कथम् एवं वर्तते इदं विश्वम् इति ऊहितुं तर्कितुं नैव शक्नोति तादृशरचनायुक्तम् इदं विश्वं तादृश अत्यन्तविचित्रम् इदं विश्वं तदेव उच्यते जीवः विचारेणापि अत्यन्तं अतर्क्य अतिविचित्ररचनस्य जीवः कथमपि एतत् प्रपञ्चे कथम् अयं प्रपञ्चः कथमस्ति इति केनापि रूपेण जीवः तर्कितुमपि न शक्नोति तादृश सृष्टियुक्तम् इदं विश्वं तादृशस्य विश्वस्य अस्य नाम विश्वस्य यतः यतः इत्यस्य अर्थः कः यस्मात् अस्य विश्वस्य यस्मात् इति एकः अर्थः परात् इति वर्तते सोऽपि अर्थः ज्ञातं वा यस्य इत्यस्य यस्मात् इत्यर्थः परात् इत्यपि अर्थः उत्कृष्टात् उत्कृष्टात् यस्मात् नाम यस्मात् नाम अत्यंत उत्कृष्टात् इत्यर्थः परात् वा अथवा अन्यः अर्थः तत्र टिप्पण्यां भवति सर्वं टिप्पण्यां लिख्यते अनन्तरं परात् अविचिन्त्य शक्तिकात् अथवा यस्मात् इत्यस्य एवमर्थः अविचिन्त्य शक्तिकात् अस्माभिः तां शक्तिं विचिन्तयितुमपि न वयं समर्थाः अतः तादृश शक्तेः सकाशात् इत्यर्थः शक्तिः का भगवान् एव
अचिंत्य अविचिंत्य शक्तिकात् शक्तियुक्तात् पुरुषात् शक्तिकात् स्वयं कर्तादिरूपात् स्वयमेव कर्ता कर्ता कहाँ भोक्ता कहाँ सर्वं करोति भगवान् एव तृणमपि न चलति तेन विना स एव भोक्तृभोज्यरूपेण अस्मासुपि स एव स्थितो वर्तते संकर्षणश्च प्रद्युम्नः तत्र भोक्षु संस्थितौ भोक्तृशक्तप्रदातारौ भोक्तारौ च विशेषतः नारायणो निरुद्धश्च भोज्यवस्तुषु संस्थितौ इत्येवमेव वर्तते अर्थात् भोजनकालेपि भोज्यपदार्थेष्वपि भगवद्रूपाणि सन्ति भोक्ता वयम् अहं भोक्ता परन्तु अस्मास्वपि भगवानेव संकर्षणश्च प्रद्युम्नः तत्र भोक्तृषु संस्थितौ संकर्षणः प्रद्युम्नः अस्माकं मध्ये अत्र स्थित्वा स एव भोजनं करोति तत्र पदार्थेषु मध्ये पुनः नारायण अनिरुद्धरूपेण तत्र स्थित्वा भोज्यपदार्थे स्थित्वा स एव अत्र आगच्छति इति सर्वत्रापि स एव कर्ता कर्तापि स एव भोक्तापि स एव अत एव उक्तम् अत्र एतत् सर्वम् अत्र उत्तरत्र स्यात् टिप्पण्यं कर्तादिरूपात् उपादानरूपाच्च उपादानरूपेण अयं विशेषः इदानीम् अस्मिन् भाष्ये माध्वभाष्ये ततः न माध्वभाष्ये केवल भगवतः निमित्तकारणत्वम् इदानीम् अत्र उपादानकारणत्वम् उच्यते एवञ्च अभिन्ननिमित्तोपादानत्वम् अद्वैतिभिः अङ्गीकृतं तथैव अत्रापि अभिन्ननिमित्तोपादानत्वम् अङ्गीक्रियते उपादानकारणमपि ब्रह्म अनन्तरं निमित्तकारणमपि ब्रह्म इति उच्यते अत्र परन्तु तैः यथा उपादानं कारणम् उच्यते तथा न उच्यते अद्वैतिभिः यथा उपादानकारणं ब्रह्म इति उच्यते तथा उपादानकारणम् अत्र न उच्यते अत्र उपादानकारणं नाम मूलकारणम् इत्येव अर्थः तदत्र टिप्पण्यां वर्तते अहम् अनन्तरं पठामः अतः अद्वैतिभिः किमुच्यते अद्वैतिभिः किमुच्यते नाम इदं जगत् वर्तते इदं जगत् जडा चेतन जडात्मकम् इदं जगत् भगवान् सृष्टिं करोति अतः सः निमित्तकारणं भगवान् यतो वा इमानि भूतानि जायन्ते येन जातानि जीवन्ति इति श्रुतिः वदति किल इमाम् एव श्रुतिं तेऽपि उदाहरन्ति अतः परन्तु निमित्तकारणत्वं भगवतः वर्तते उपादानकारणत्वमपि वर्तते उपादानकारणत्वं नाम किम् उपादानत्वं नाम किम् परिणामित्वं नाम किम् विवर्तत्वं नाम किम् उपादानत्वं नाम किम् इति चेत् मृत् वर्तते कुम्भारः आगच्छति मृदं स्वीकृत्य सः चक्रादिषु स्थापयित्वा घटं निर्माति एवञ्च मृद्विकारः एव घटः संस्थाविशेषः घटः घटस्य उपादानं कारणं किं मृत् निमित्तकारणं किं कुम्भकारः कुलालः एवञ्च कुलालः निमित्तकारणम् उपादानकारणं किं मृत् एवञ्च यदेव वस्तु अन्यद्रूपेण विकारं प्राप्नोति अन्यद्रूपेण परिणमति तद्वस्तु उपादानमिति उच्यते अद्वैतमतेपि सत्यं ज्ञानमनन्तं ब्रह्म इति तस्य स्वरूपलक्षणम् उच्यते ब्रह्मा पुनः निर्गुणः ब्रह्म भवतु तद्ब्रह्म एव जगदात्मना नैव परिणमति यथा मृत् जगदात्मना परिणमति तद्वदेव ब्रह्म
जगदात्मना न परिणमति विवर्तः विवर्तत्वं वर्तते उपादानत्वेन अभिमत वस्तुसत्ता समानसत्ता कस्ते सति तदवस्था विशेषरूपत्वं तदवस्था विशेषरूपत्वं परिणामित्वम् उपादानत्वेन अभिमत वस्तुसत्ता विभिन्नसत्ताकत्वे सति तदवस्था विशेषरूपत्वं विवर्तत्वम् इति विवर्तत्वस्य लक्षणम् अनन्तरं वदामि अतः ब्रह्मा एव जगदात्मना नैव परिणमति अतः मृदि यथा उपादानत्वं घट उपादानत्वं वर्तते तथा ब्रह्मणि जगदुपादानत्वं नाङ्गीकृतं परन्तु ब्रह्म उपादानं कारणं कथम् इति चेत् ब्रह्मणि माया वर्तते माया पुनः जगदात्मना परिणमति एवञ्च यद्यपि माया जगतः उपादानम् इत्युच्यते जगतः उपादानं किं माया मायायां जगदुपादानत्वं वर्तते मायायां यज्जगदुपादानत्वं वर्तते तदुपादानत्वं माया ब्रह्मनिष्ठा अतः मायायां विद्यमानं यदुपादानत्वं तत् तत्र आरोप्यते कुत्र ब्रह्मणि वर्तते इति अतः ब्रह्मणः उपादानत्वम् अङ्गीक्रियते साक्षात् यथा माया उपादानं भवति जगतः तथा ब्रह्म जगदुपादानं न इति अद्वैतानां सिद्धान्तः अतः आरोपित उपादानत्वं तत्र वर्तते अन्यत्र विद्यमानं यत् उपादानत्वं तत् ब्रह्मणि आरोप्यते अतः आरोपित उपादानत्वं ब्रह्मणि अङ्गीक्रियते तथा अतः अद्वैतिभिः अभिन्न निमित्त उपादानत्वं ब्रह्मणः वर्तते इति उच्यते तद्वदेव अत्र पुनः उपादानत्वमपि इदानीम् अङ्गीक्रियते अत्र अङ्गीकृतम् उपादानत्वं मायायां विद्यमानं यदा उपादानत्वमासीत् तस्य आरोपः यथा क्रियते तथा न अत्र विभिन्नरूपेण उपादानत्वम् अत्र उत्तरत्र उच्यते अत्र एवञ्च शक्तिकात् स्वयं कर्तादिरूपात् उपादानरूपाच्च यस्मात् इत्यस्य उक्तं यस्मात् जन्मादि भवति तद् ब्रह्म इति सूत्रार्थः यस्मात् जन्मादि भवति तद् ब्रह्म इति ब्रह्मणः लक्षणम् अत्र उक्तं जन्माद्यस्य यतः जन्मादि अस्य यतः अस्य प्रत्यक्षप्रभितस्य प्रपञ्चस्य अत्यन्तविचित्रात्मकस्य ब्रह्मादि विरिञ्च्यादि स्थावर अनन्तकर्तृभोक्तृयुक्तस्य नानाविधकर्मफलायतनस्य जीव अतर्क्य अतिविचित्ररचनस्य अस्य विश्वस्य जन्मादि उत्पत्तिस्थिति लय नियमन ज्ञान अज्ञान बन्ध मोक्षाः यतः यस्मात् संभवति तद् ब्रह्म एवञ्च अथातो ब्रह्म जिज्ञासा इति सूत्रेण ब्रह्म जिज्ञासितव्यः इति उक्तं किं तद् ब्रह्म अस्माभिः तस्य विचारः करणीयः इति चेत् किं तद् ब्रह्म न ज्ञायते किल इति चेत् जन्माद्यस्य यतः इति सूत्रेण लक्षणमुक्तं किं लक्षणं यस्मात् जगतः उत्पत्तिस्थित्यादयः सम्भवन्ति तत् ब्रह्म इति ब्रह्मणः लक्षणम् अत्र सम्यक् प्रतिपादितम् एवञ्च एतत् लक्षणं कुत्र वर्तते यत्र वर्तते तदेव ब्रह्म एतद् लक्षणं पुनः जीवे नास्ति जीवे अतिविचित्रात्मकस्य अस्य प्रपञ्चस्य जन्मादि दातुं शक्यते वा सः ददाति वा नैव ददाति तस्मिन् एतत् न सम्भावितम् अतः जन्मादि प्रदत्वम् उत्पत्तिस्थितिलय नियमन ज्ञानाज्ञान रूप अष्टकर्तृत्वं भगवतः एव वर्तते अतः ब्रह्मशब्देन भगवान् हरिः विष्णुः एव स्वीकर्तव्यः न पुनः जीवः
जीवस्य एतावत् सामर्थ्यं नास्ति इति सिद्धान्तः क्रियते। एवं सिद्धान्तः एवं क्रियते। जन्माद्यस्य एतः इति सूत्रस्य अद्वैते अपरतापि व्याख्यानं क्रियते। अत्र संगतिः वक्तव्या। विषयो विषयश्चैव पूर्वपक्षस्ततोत्तरम्। विषयो विषयश्चैव पूर्वपक्षः ततोत्तरम् संबन्धश्चेति संगतिः आहुरधिकरणं विदाः बुधाः। अधिकरणं नाम एतत् सर्वमपि आवश्यकं। विषयः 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 इत्यस्य प्रथमविषयः षण्मुखषकारः विषयः। विषयवाक्यं किम् इति वक्तव्यं। प्रतिसूत्रं प्रति अधिकरणम् अस्माभिः एतत् पञ्च वक्तव्यं भवति। विषयः कः, विषयवाक्यं किं, जन्माद्यस्य सूत्रस्य एतदेव विषयवाक्यं, तदेव विषयवाक्यं। विषयः कः, विषयः इत्यत्र शा इति वर्तते किल, शङ्करशकारः। ज्ञातं वा? वि शा यः, शा इत्यस्य शङ्करशकारः। शङ्कर इति लेखनसन्दर्भे यः शकारः उपयुज्यते सः षण्मुखशकारः। नाम षण्मुख इति लेखने यः शकारः लिख्यते सः शकारः विषयः। अन्यः शकारः तदेव भवतु। यस, करेक्ट। प्रथमशकारः षण्मुखशकारः, द्वितीयशकारः शङ्करशकारः इति उच्यते। अस्माभिः परिचयार्थम् एवम् उच्यते। षण्मुख इत्यत्र प्रथमशकारः विषयः, द्वितीयशकारः शम्भुः इत्यत्र सः शकारः। प्रथमविषयः इत्यस्य अर्थः विषयवाक्यं, विषयवाक्यं। द्वितीयविषय इत्यस्य संशयः इत्यर्थः संस्कृतभाषायां। तथा वर्तते। अतः संशयः कः इति वक्तव्यं भवति। किं तदेव संशयः? जीवः वा भगवान् ब्रह्मा विष्णुर्वा जगज्जन्मादिकर्ता इति संशयः तत्प्रदर्शितम्। अनन्तरं पूर्वपक्षः जीव एव भवितुम् अर्हति, ब्रह्मशब्देनापि जीवस्यैव कथनात् इति। तत् समीचीनम् अत्र प्रतिपादितं। टीकायां पुनः जीवः एव कथं ब्रह्मशब्दार्थः भवितुम् अर्हति इति सम्यक् उक्तम्। अनन्तरं पूर्वपक्षस्ततोत्तरं सिद्धान्तः वर्तते अत्र। सिद्धान्तस्तु विष्णुरेव जगज्जन्मादिकर्ता इति सिद्धान्तः उच्यते अत्र। एवञ्च अत्र अद्वैतमते जन्माद्यस्य यतः इत्यत्र अत्र भाष्येन उपलभ्यते, अद्वैतभाष्येन उपलभ्यते। अन्यस्मिन् ग्रन्थे अप्पय्यदीक्षितैः न्यायरक्षामणि इति
सिद्धान्तलेशसङ्ग्रहः इति च ग्रन्थः अपैदीक्षितैः लिखितं। न्यायरक्षामणि इति विशेषरूपेण व्याख्यानं लिखितं भाष्यस्यैव। तत्रस्थ विषयं संगृह्य न्यायरक्षामणि इति लिखितं। तत्र लिख्यते जन्माद्यस्य यतः इत्यत्र पदच्छेदः एवमपि कर्तुं शक्यते। कथं? जन्म आद्यस्य यतः, जन्म प्लस आद्यस्य प्लस यतः, एवमपि विग्रहवाक्यं भवितुम् अर्हति। जन्मादि अस्य यतः इति सर्वैः तथैव क्रियते, परन्तु एवमपि वक्तुं शक्यते जन्म आद्यस्य, जन्म प्लस आद्यस्य, जन्माद्यस्य इति सवर्णदीर्घसन्धिः। एवञ्च आद्यस्य जन्म यतः तद्ब्रह्म इति भवति। आद्यस्य, आद्यः कः? आदौ भवः आद्यः। प्रथमं कः उत्पन्नः? नाभिकमलात् चतुर्मुखब्रह्म उत्पन्नः। अतः आद्यः कः? चतुर्मुखब्रह्म। आद्यस्य चतुर्मुखब्रह्मणः यतः जन्म, जन्मदाता यः वर्तते विष्णुः, तत् ब्रह्म इत्यपि आद्यस्य जन्म यतः तद्ब्रह्म इत्यपि वक्तुं शक्यते। अपैशिक्ष्यते उच्यते। अतः एवञ्च विषयवाक्यम् आवश्यकं किल? पुनः एतत् सर्वं वक्तव्यम्। एवम् उक्तं चेत् यदि जन्मादि अस्य यतः इति यदि उच्यते तर्हि यतो वा इमानि भूतानि जायन्ते इति विषयवाक्यं भवति। आद्यस्य जन्म यतः इति विग्रहकरणे, पदच्छेदकरणे विषयवाक्यं किम् इति चेत् विषयवाक्यमपि श्रुतौ वर्तते। किमिति? हिरण्यगर्भः समवर्तताग्रे भूतस्य योनिः इति वर्तते। हिरण्यगर्भः समवर्तत अग्रे, अग्रे जगत्सृष्टौ अग्रे प्रथमतः हिरण्यगर्भः समवर्तत, सः समुत्पन्नः हिरण्यगर्भः, स एव ब्रह्म। विषयवाक्यं तदेव। तदानीं विषयवाक्यम् अन्यद् भवति। तदानीम् एवञ्च हिरण्यगर्भस्य जन्म यतः सम्भवः, यतः उत्पत्ति जन्म भवति भगवतः सकाशादेव किल। अतः भगवतः लक्षणम् उक्तं भवति, ब्रह्मणः लक्षणम् उक्तं भवति इति तथापि वर्णनं कुर्वन्ति। अनन्तरं तस्य पुनः टिप्पण्यां तस्य खण्डनं वर्तते। तस्य खण्डनं पुनः टिप्पण्यां वर्तते। अपैदीक्षिते तदा लिखितं, परन्तु टिप्पणी मध्ये किमुच्यते? एवं पदच्छेदः न करणीयः। कुतः इति चेत् जन्मादि अस्य यतः इति विग्रहवाक्यम् अद्वैतमतेपि वर्तते। अस्य प्रत्यक्षप्रमितस्य प्रपञ्चस्य जन्मादि उत्पत्तिस्थितिलयाः यतः सम्भवन्ति, यतः सम्भवति तद्ब्रह्म। उत्पत्तिस्थितिलयादि यतः सम्भवति तद्ब्रह्म, अर्थात् ब्रह्म नाम भगवान् एव इति तत्र लिखितं। तेन किं भवति? उत्पत्तिर्वर्तते, स्थितिः भवति, लयोऽपि भवति। एवञ्च यः उत्पत्तिं करोति, घटं यः उत्पत्तिं करोति कुलालः, सः निमित्तकारणं भवति। यदि घटः कुलाले एव लयं गच्छति चेत् लयः घटः कुलालः उपादानं कारणं भवति। परन्तु घटः कुत्र लयं गच्छति? मृदि लयं गच्छति। मृदो मृदः, मृदि लयं गच्छति, अतः मृत् उपादानं भवति। अद्वैतमते किमुच्यते? ब्रह्मणः सकाशादेव उत्पत्तिः स्थितिः लयः अपि तस्मिन्नेव गच्छति। अतः अद्वैतमते ब्रह्म उपादानं कारणम्। उपादानं कारणं नाम तत्रैव लयः भवेत्। अतः ब्रह्मणः अभिन्ननिमित्तोपादानत्वम्। यद्यपि साक्षात् ब्रह्मणि एव लयः इति न, मायायां लयः, माया पुनः ब्रह्माश्रिता वर्तते। अतः ब्रह्मणि उपचारः। उपचारः नाम किम्? उपचारः नाम गौणप्रयोगः।
औपचारिकप्रयोगः ज्ञातं वा? औपचारिकप्रयोगः, उपचारः इत्यस्य भोजने उपचारं करोति सा न, औपचारिकप्रयोगः गौणप्रयोगः। मुख्यप्रयोगः उपादानकारणं माया, गौणप्रयोगः कुत्र? ब्रह्मणि। हाँ एवम् औपचारिकप्रयोगः इति उच्यते। एवञ्च अतः लयकारणत्वं वक्तव्यम्। यदि लयकारणत्वं न उच्यते तर्हि मायापि उपादानं कारणं न भवति। यतः एतत् जगत् लयं गच्छति इति वक्तव्यं। केवलम् उत्पद्यते इति कथ्यते चेत् सः निमित्तकारणं भवति, उपादानं कारणं कदा भवति? लयकारणत्वं वक्तव्यम्। अतः आद्यस्य जन्म यतः इति पदच्छेदः यदि भवति तर्हि केवलम् उत्पत्तिकारणत्वं स्यात्। लयकारणत्वम् उक्तं वा? नैव। आद्यस्य चतुर्मुखब्रह्मणः यतः जन्म तद्ब्रह्म समीचीनं, परन्तु ब्रह्मणः केवलं जन्म उक्तं भवति। इदानीं जन्मकारणत्वम् उक्तं, स्थितिकारणत्वम् उक्तं वा? लयकारणत्वम् उक्तं वा? न उक्तं। एवं चेत् यदि लयकारणत्वं न उच्यते तर्हि उपादानत्वं न सम्भवति। अतः अपसिद्धान्तः भवति। अद्वैतमते अङ्गीकृतं वर्तते उत्पत्तिस्थितिलयकारणत्वमिति शङ्कराचार्यैः उक्तम्। एवञ्च यदि आद्यस्य जन्म यतः इति पदच्छेदं करोति तर्हि निमित्तकारणत्वमेव ब्रह्मणः सिद्ध्यते, उपादानकारणत्वं न सिद्ध्यते, अपसिद्धान्तः भवति इति आद्यस्य जन्म यतः इति पदच्छेदं न स्वीकरणीयम् इति टिप्पण्याम् उक्तम्। विशेषरूपेण तदुक्तम्। बहुवारं मया तत्सर्वं पाठितम्। विशेषः तस्य टिप्पणी पुनः न्यायरक्षामणि इति नैव, अन्येन न्यायरक्षामणि इति ग्रन्थः अपैदीक्षितैः विरचितः, विशेषग्रन्थः विरचितः भाष्यस्य उपरि, अद्वैतभाष्यस्य उपरि। तदुपरि काचित् टिप्पणी वर्तते। टिप्पण्याम् अयं विषयः विलिखितः। हरये नमः। अतः जन्मादि अस्य यतः इति एवम् अत्र सूत्रार्थः सम्पन्नः। एवञ्च अत्रापि किं स्वीक्रियते? उपादानत्वं स्वीक्रियते इति अत्र उक्तं। कीदृशम् उपादानत्वं स्वीक्रियते इत्यादीनाम् इदानीम् अस्माभिः वक्तव्यं भवति। एवञ्च इदानीं टीका द्रष्टव्या। इदानीम् एतावत्पर्यन्तं यदुक्तं तस्य टीका। तत्पूर्वम् अवतरणिका भाष्यम् इति वर्तते। ननु पूर्वत्र इति यो वै भूमा ननु पूर्वत्र इति आरम्भः। ಅದು ವಿಭಿನ್ನಂ ವರ್ತತೆ ಪೇಜ್ ನಂಬರ್ एतत् प्रयच्छतु। उपलब्धं वा? यो वै भूमा इत्यत्र भूमशब्देन आत्मा वा इत्यत्र आत्मशब्देन जीवम् अभिपेत्य सूत्रकारेण ब्रह्मजिज्ञासा इत्यत्र ब्रह्मशब्देनापि तं जीवमेव आह भूमादिवाक्यात् प्राक् पत्यादिप्रियता संसूचनाय तत्र तत्र जीवस्यैव बोध्यत्वादित्यर्थः इति उक्तम् अस्माभिः। अतः ब्रह्मशब्दस्य जीवे रूढत्वादपि तथा इत्याह बृहत् इति
एतत् विशेषरूपेण अत्र लिखितम्। ओहो, पद्मावती नास्ति किल? अस्ति वा? इदानीं तत्र पश्यतु। इदानीं ब्रह्मशब्दस्य जीवे रूढिः वर्तते इति उच्यते। ह्यः उक्तं तावत्पर्यन्तम्। आत्मशब्देन जीव वक्तव्यं वर्तते। अत्र यो वै भूमा तत्सुखम् इति विषयवाक्यं गृहीतं। यो वै भूमा तत्सुखम्, तत्र यो वै भूमा इत्यत्र भूमिशब्देन जीवः एव ग्रहीतुं शक्नोति इति उक्तम्। अनन्तरं आत्मावारे द्रष्टव्य श्रोतव्यो मंतव्यः निदिध्यासितव्यः इति उक्तम्। तत्र आत्मावारे द्रष्टव्यः इत्यत्र आत्मा इति कः? अतति व्याप्नोति इति आत्मा इति परमात्मा इति अस्माभिरुच्यते। परन्तु इदानीं पूर्वपक्षी वदति आत्मा इति शब्देनापि आत्मा शब्दः अमरकोशे एव जीवे प्रयुक्तः। एवञ्च आत्मा नाम जीवः। अतः जीवम् अभ्युपेत्य सूत्रकारेण ब्रह्मजिज्ञासा ब्रह्मशब्दः इदानीम् अथादो ब्रह्मजिज्ञासा इत्यत्र जीवजिज्ञासा एव करणीया। नैव तत्र ब्रह्मशब्दः वर्तते किल इति चेत् अथादो ब्रह्मजिज्ञासा इति उक्तं, जीवजिज्ञासा इति कुत्र उक्तं? न उक्तं। ब्रह्मजिज्ञासा इति वर्तते। ब्रह्मशब्दोऽपि जीवे वर्तते इति उक्तं। कुत्र? बृहज्जातिजीवकमलासन शब्दराशिषु इत्यत्र इदु वर्तते। एतेषु अर्थेषु बृहत् शब्दः निष्पन्नः, ब्रह्मशब्दः निष्पन्नः। अतः जीववाचकत्वं ब्रह्मशब्दस्य वर्तते इति उक्तम्। बृहत् ब्रह्म इति उक्तं किल? बृहन्तो हि अस्मिन् गुणाः ब्रह्म इति बृहत् शब्देन ब्रह्म इत्यस्य भगवान् विष्णुः गुणपरिपूर्णः विष्णुः इत्यर्थोऽपि तत्रैव वर्तते किल? वेदः इति अर्थः वर्तते, ब्राह्मणजातिः इत्यर्थः वर्तते। एवञ्च विष्णुः अपि वर्तते किल इति चेत् अत्र अयं विशेषः उच्यते। तथा न जीवे ब्रह्मशब्दः रूढः, जीवे ब्रह्मशब्दः रूढः तद्वदामि। ब्रह्मणि पुनः ब्रह्मशब्दः योगः। शब्दाः एवं चत्वारः शब्दाः भवन्ति। रूढशब्दाः, योगशब्दाः, युगरूढाः, यौगिकरूढाः इति शब्दाः वर्तन्ते। रूढिशब्दाः रूढः, रूढशब्दाः रूढिः शक्तिः, रूढियुक्तः रूढः। रूढः कः? इदानीम् एतदुच्यते। एतत् किं? पुस्तकं। कुतः पुस्तकम् एतत्? तावदेव। रूढो नाम कः? रूढो नाम कः? कन्वेन्शन्। न, रूढो नाम अनादिपरम्परया एतस्मिन्नर्थे अयं शब्दः प्रयुक्तः। एवं भगवदिच्छा वर्तते। पुस्तकम् इति शब्देन एतादृशस्य अर्थस्य बोधो भवतु इति ईश्वरसङ्केतः वर्तते। अतः पुस्तकं नाम एतदेव। अत्र रूढः। पङ्कजशब्दः वर्तते। पङ्कजशब्दः योगरूढः। पङ्के जायते इति पङ्कजम्, पङ्के जायते इति पङ्कजम्। एवञ्च पङ्कजशब्दः योगेनापि पङ्के एव कमलम् उत्पद्यते। अतः पङ्कजशब्दः योगेन कमलवाची, कमल इत्यर्थं ददाति। पङ्कजमानया इत्युक्ते सर्वेषां ज्ञानं वर्तते।
कमलम् एव आनयति पङ्कजमानय इत्यस्य। एवञ्च रूढिरपि वर्तते योगोऽपि वर्तते, तत्र उभयमपि वर्तते। अतः योगरूढिशब्दः पङ्कजशब्दः योगरूढिशब्दः, रूढिरपि वर्तते, अतः योगरूढिशब्दः भवति। क्वचित् प्रदेशे केवलं योगः भवति, रूढिः न, योगः एव भवति, योगेनैव अर्थज्ञानं भवति। इदानीं ब्रह्मशब्दः वर्तते, अत्र तदेव उच्यते, ब्रह्मशब्दः वर्तते। ब्रह्मशब्दस्य भगवान् इति अर्थः कथं? रूढिः जीवे वर्तते, वेदे वर्तते, भगवान् इत्यर्थे योगः वर्तते। बृहत् ब्रह्म, बृहत् यत्र बृहत्वं वर्तते तद् ब्रह्म। बृहत्वं नाम केन रूपेण बृहत्वम् इति विचार्य देशतः कालतः गुणतः, कालतोपि बृहत्वं देशतोपि बृहत्वं गुणतोपि बृहत्वं वर्तते। अतः बृहत् नाम किं? ब्रह्म। किं तत्? विष्णुरेव। अतः ब्रह्मशब्दः विष्णुवाचकः। कथं? योगेन इति वदन्ति इति अत्र पूर्वपक्षः क्रियते। अतः योगात् रूढिर्बलीयसी इति वर्तते न्यायः। योगात् रूढिः बलीयसी, योगादपि रूढेः बलवत्वं वर्तते। अतः ब्रह्मशब्दस्य रूढिः जीवे वर्तते, योगः ब्रह्मणि वर्तते, अर्थात् विष्णौ वर्तते। अतः योगाद् रूढिर्बलीयसी इत्युक्तत्वात् अत्र ब्रह्मशब्देन जीव एव ग्रहणीयः। कथं ब्रह्म गृहीतुम् उच्यते? तदेव उच्यते। लब्धात्मिका सती रूढिः भवेद् योगापहारिणी इति। कल्पनीयात् लभते नात्मानं योगबाधतः इति लिखितम्। टीका टीकायामपि न लिखितम्। रूढिः योगम् अपहरति इति लिखितम्। रूढिः योगम् अपहरति इति न्यायात् इति कुत्र लिखितम्? इति न्यायात्। अतः बृहत्वगुणयोगेन भगवत्परता। ज्ञातं वा? तत्रैव पञ्चमवाक्यं तत्रैव। शब्दराशिः वेदः। शब्दराशिः अपि वेदः, वेदः अपि ब्रह्मशब्देन उच्यते। अनन्तरं रूढिः योगम् अपहरति इति न्यायात्। रूढिः योगम् अपहरति, अतः रूढिः योगापहारिणी इति वर्तते। रूढिः योगापहारिणी। एवञ्च योगेन यः अर्थः उपवर्ण्यते तस्मादपि रूढिः बलीयसी, बलवत्तरा वर्तते। तस्य पुनः हिंदी भाषायाम् अनुवाद प्रसंगे पूर्णश्लोकः लिखितः, सोऽपि आवश्यकः। लब्धात्मिका सती रूढिः भवेद् योगापहारिणी कल्पनीयात् लभते नात्मानं योगबाधतः। एतद् कुत्रापि न लिखितं, विशेषरूपेण अत्र लिखितम्। अर्थात् प्रतिष्ठित अधिकस्य अधिकं फलम, क्लृप्त रूढ़ी योग शक्ति को बाधा देती है और कल्पनीय रूढ़ी योग शक्ति के निकट परास्त हो जाती है। इस न्याय के अनुसार योग शक्ति से रूढ़ शक्ति का प्राबल्य अधिक ज्ञात होता है। अतः बृहत्व अर्थात विशालत्व गुण के योग कारण ब्रह्मन शब्द की रूढ़ी से भगवान को न मानकर जीव को ही समझा जाएगा। यह पूर्व पक्षीय अभिप्राय है। उपलब्धं वा?
तत् तद मया अतः एवं कृतम् इम्पार्टेण्ट् लिखितं श्लोकः इम्पार्टेण्ट् तत् लब्धात्मिका सती रूढिः भवेद् योगापहारिणी यदि क्लृप्तः भवति तर्हि रूढिर्भवति अनादिसम्प्रदायेन तस्मिन्नर्थे एव यदि शब्दस्य प्रयोगो वर्तते तर्हि रूढिः भवति सा तादृशी रूढिः योगम् अपहरति योगावहारिणी भवति रूढिः परन्तु कुत्रचित् प्रदेशे रूढिर्न भवति अस्माभिः रूढिः अनन्तरं स्थाप्यते तर्हि तत्र योगः यदि भवति तर्हि योगस्यैव आधिक्यं तदानीं परन्तु परम्परायां यदि एकस्मिन् अर्थे शब्दस्य प्रयोगः रूढिर्भवति तर्हि सा रूढिः योगादपि प्रबला भवति अतः अत्र बृहजादिजीवकमलातनशब्दराशिषु इत्युक्तत्वात् जीवे अनादिकालतः रूढिरेव वर्तते ब्रह्मणि बृहत् ब्रह्म इति योगेन ब्रह्मशब्दस्य निष्पत्तिं विधाय विष्णुर्थकत्वम् उच्यते अतः रूढैः योगापहारिणी योगादपि बलीयसी इति उच्यते हरे नमः